अथ 29तमः सर्गः। ततस्ताम् रजनीम् व्युष्य भरतः सपरिच्छदः कृतातिथ्यो भरद्वाजम् कामादभिजगामः। तमर्षिः पुरुषव्याघ्रम् प्रेक्ष्य प्राञ्जलिमागतम् हुताग्निहोत्रो भरतम् भरद्वाजोऽभ्यभाषत कच्चिदत्र सुखारात्रिस्तवास्मद्विषये गता समग्रस्ते जनः कच्चिदातिथ्येषम् समे नघा। तमुवाचाञ्जलिम् कृत्वा भरतोऽभिप्रणम्य च आश्रमादुपनिष्क्रान्तमृषिमुत्तमतेजसम् सुखोषितोऽस्मि भगवन् समग्रबलवाहनः बलवत्तर्पितश्चाहम् बलवान् भगवन् स्वया अपेतक्लमसन्तापाः सुभिक्षाः सुप्रतिश्रयाः अपि प्रेष्यानुपादाय सर्वे स्म सुसुखोषिताः आमन्त्रयेऽहम् भगवन् कामम् त्वामृषि सत्तमा समीपम् प्रस्थितम् भ्रातुर्मैत्रेणेक्षस्व चक्षुषा आश्रमन्तस्य धर्मज्ञ धार्मिकस्य महात्मनः आचक्ष्वकतमो मार्गः कियानिति च शंसमे इति पृष्टस्तु भरतम् भ्रातुर्दर्शनलालसम् प्रत्युवाच महातेजा भरद्वाजो महातपाः भरतार्धतृतीयेषु योजनेष्वजने वने चित्रकूटगिरिस्तत्र रम्यनिर्झरकाननः उत्तरम् पार्श्वमासाद्य तस्य मन्दाकिनी नदी पुष्पितद्रुमसञ्छन्ना रम्यपुष्पितकानना अनन्तरम् तत्सरितश्चित्रकूटम् च पर्वतम् तयोः पर्णकुटीम् तात तत्र तौ वसतो ध्रुवम् दक्षिणेन च मार्गेण सव्यदक्षिणमेव च गजवाजसमाकीर्णाम् वाहिनीम् वाहिनीपते वाहयस्व महाभाग ततो द्रक्ष्यसि राघवम् प्रयाणमिति च श्रुत्वा राजराजस्य योषितः हित्वा यानानि यानार्हा ब्राह्मणम् पर्यवारयन् वेपमाना कृशादीना सह देव्या सुमित्रया कौसल्या तत्र जग्राह कराभ्याम् चरणौ मुनेः असमृद्धेन कामेन सर्वलोकस्य गर्हिता कैकेयी तत्र जग्राह चरणौ सव्यपत्रपा तम् प्रदक्षिणमागम्य भगवन्तम् महामुनिम् अदूराद्भरतस्यैव तस्थौ दीनमनास्तदा तत्र पप्रच्छ भरतम् भरद्वाजो महामुनिः विशेषम् ज्ञातुमिच्छामि मातॄणाम् तव राघव एवमुक्तस्तु भरतो भरद्वाजेन धार्मिकः उवाच प्राञ्जलिर्भूत्वा वाक्यम् वचनकोविदः यामिमाम् भगवन्दीनाम् शोकानशनकर्षिताम् पितुर्हि महिषीम् देवीम् देवतामिव पश्यसि एषा तम् पुरुषव्याघ्रम् सिंहविक्रान्तगामिनम् कौसल्या सुषुवे रामम् धातारमदितिर्यथा अस्या वामभुजम् श्लिष्टा या सा तिष्ठति दुर्मनाः इयम् सुमित्रा दुःखार्ता देवी राज्ञश्च मध्यमा कर्णिकारस्य शाखेव शीर्णपुष्पावनान्तरे एतस्यास्तौ सुतौ देव्याः कुमारौ देववर्णिनौ उभौ लक्ष्मणशत्रुघ्नौ वीरौ सत्यपराक्रमौ यस्याः कृतेन रव्याघ्रौ जीवनाशमितो गतौ राजा पुत्रविहीनश्च स्वर्गम् दशरथो गतः क्रोधनामकृतप्रज्ञाम् दृप्ताम् सुभगमानिनीम् ऐश्वर्यकामाम् कैकेयीमनार्यामार्यरूपिणीम् ममैताम् मातरम् विद्धि नृशंसाम् पापनिश्चयाम् यतो मूलम् हि पश्यामि व्यसनम् महदात्मनः इत्युक्त्वा नरशार्दूलो बाष्पगद्गदया गिरा विनिश्वस्य सताम् राक्षः क्रुद्धो नाग इव श्वसन् भरद्वाजो महर्षिस्तम् ब्रुवन्तम् भरतम् तदा प्रत्युवाच महाबुद्धिरिदम् वचनमर्थवित् न दोषेणावगन्तव्या कैकेयी भरतत्वया रामप्रव्राजनम् ह्येतत् सुखोदर्कम् भविष्यति देवानाम् दानवानाम् च ऋषीणाम् भावितात्मनाम् हितमेव भविष्यद्धि रामप्रव्राजनादिह
अभिवाद्य तु संसिद्धः कृत्वा चैनम् प्रदक्षिणम् आमन्त्र्य भरतः सैन्यम् युज्यतामिति चाब्रवीत् ततो वाजरथान् युक्त्वा दिव्यान् हेमविभूषितान् अध्यारोहत्प्रयाणार्थम् बहून् बहुविधो जनः गजकन्या गजाश्चैव हेमकक्ष्याः पताकिनः जीमूता इव घर्मान्ते सघोषाः सम्प्रतस्थिरे विविधान्यपि यानानि महान्ति च लघूनि च प्रययुः सुमहार्हाणि पादैरपि पदातयः अथ यानप्रवेकैस्तु कौसल्या प्रमुखा स्त्रियः रामदर्शनकाङ्क्षिण्यः प्रययुर्मुदितास्तदा चन्द्रार्कतरुणाभासाम् नियुक्ताम् शिबिकाम् शुभाम् आस्थाय प्रययौ श्रीमान् भरतः सपरिच्छदः सा प्रयाता महासेना गजराजसमाकुला दक्षिणाम् दिशमावृत्य महामेघ इवोत्थितः वनानि च व्यतिक्रम्य जुष्टानि मृगपक्षिभिः गङ्गायाः परवेलायाम् गिरिष्वथ नदीष्वपि सा सम्प्रहृष्टद्विपवाजियूथा वित्रासयन्ती मृगपक्षिसङ्घान् महद्वनम् तत्प्रविगाहमानारराजसेना भरतस्य तत्र इत्यार्षे श्रीमद् रामायणे वाल्मीकीये आदिकाव्ये अयोध्याकाण्डे 29तमः सर्गः।